न निरग्निर्न चाक्रियः यम् सन्न्यासमिति प्राहुः योगन्तौ विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् नात्मानमवसाधयेत् आत्मै वह्यात्मनो बन्धुः आत्माइवारी पुरात्मनः बंधुरात्मात्मनः सतस्य ये नात्माइवात्मनः जितः आनात्मानः स्तुष्ट्रुत्वे वर्तेतात्माइवाशत्रुवतः जितात्मानः प्रशान्तस्या परमात्मा समाहितः दुषितोष्णसुखदो केशो तथा मना पमानयो हो न्यानविग्ना त्रप्तात्मा कुटस्थो विजितेन्द्रिया योगी समलोष्टाश्मा कांचना हा सोहरुन मित्रार्युदासीना साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानम् रहसि स्थितः चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचम् चैलाजिनकुशोत्तरम् तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समङ्कायशिरोग्रीवम् धारयन्न चलम् स्थिरः सम्प्रेक्ष्य नासिकाग्रम् स्वम् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारिप्रते स्थितः मनःसंयम्यमच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवम् सदात्मानम् योगी नियत मानस शांति निर्वाण परमा मत संस्था मधिगछति नात्यश्नतस्तु योगोस्ति न ना चैकांत स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतञ्चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्पृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः परमते चित्तम् योगसेवया यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकैयत्तत् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायम् चितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभम् मन्यते नाधिकन्ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते सौविद्या दुःखसंयोगवियोगै योगसञितम् स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्पा न शेषतः मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थम् मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो ये यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् आत्मन्येववशन्नयेत् प्रशान्तमनसं योगिनं योगिनम् सुखमुत्तमम् उपैतिशान्तरजसम् ब्रह्मभूतमकल्मषम् युञ्जन्नेवम् सदात्मानम् योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो माम् पश्यति सर्वत्र सर्वञ्च मयि पश्यति तस्याहन्न प्रणश्यामि स च मेन प्रणश्यति सर्वभूतस्थितैयो माम् भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समम् पश्यति योऽर्जुन सुखौ वा यदि वा दुःखम् स योगी परमो मतः अर्जुन उवाच यो यै योगस्त्वया प्रोक्तः सौम्येन मधुसूदन एतस्याहन्न पश्यामि चञ्चलत्वात् स्थितिम् स्थिराम् चञ्चलम् हि मनः कृष्ण प्रमाथिबलवदृढम् तस्याहन्निग्रहम् मन्ये वायोरिवसु दुष्करम् श्रीभगवानुवाच असंशयम् महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वास्यात्मनातु यतत शक्यो वाप्तुमुपायतह अर्जुन उवाच अयति श्रद्धयो पेतह योगाचलित मानसह योगा कांगतिं कृष्ण गच्छति कच्छिन्नो भयविप्रष्टह चन्ना प्रमि वस्नश्यति अप्रतिष्ठो महाबाहो विमोठो ब्राह्मणपति एतन्मे संशयं कृष्ण चेत् तुमर्हस्य शेषतः द्वदन्य संशयस्यास्य चेतानह्युपपद्यते श्री भगवानुवाच पार्थ नैवेहना मुत्रा विनाशस्तस्य विद्यते नहि कल्याणकृतकश्चित दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उशीत्वा शाश्वते समाः शुचिनां श्रीमतां गेहे योगभ्रष्टो विजयते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तम् बुद्धिसंयोगम् लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य वर्तते प्रयत्नतात् प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति पराङ्गतिम् तपस्वीभ्योथिको योगी ज्ञानेभ्यो मतोथिक कर्मेभ्यो योगी तस्मागी भवाजुन योगी नाम मद्गते नात्म श्रद्धावान् भजते यो मां समे युक्त तमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाय योगशास्त्रे श्री कृष्णार्जुन योग संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहम् त्वा सर्वपापेभ्यः मोक्षयिष्यामि माशु